अंत्याः चतस्रः जगत्याः श्रीतापसमन्युर्देवता मन्युरिन्द्रो मन्युरेवास इति बीजम् अभीः मन्युरिति शक्तिः संसृष्टम् धनमिति कीलकम् श्रीतापसमन्युरुद्रः प्रीत्यर्थे होमाङ्ग न्यासे विनियोगः ॐ तं दृष्टम् धनमुभयम् अङ्गुष्टाभ्यां नमः हृदयाय नमः ॐ तमाकृतमस्मभ्यम् दत्ताम् तद्वनेभ्यां नमः जलसे स्वाहा ॐ वरुणश्च मन्युः मध्यमाभ्यां नमः शिखाये वशटा ॐ भयम् तथा आनाहृदयेषु अनामिकाभ्यां नमः कवचायुम् ॐ क्षत्रपःपराजितासः कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वोक्षण ॐ अपनिनयन्ताम् करतलकरपृष्ठाभ्यां नमः अस्त्राय पटस्मरोमिति दिग्बन्धः अतध्यानम् ॐ ज्वलनार्कप्रतीकाशम् जटामकुटमण्डितम् ब्रह्मश्रिया विराजन्तम् दीप्यमानमुखाम्भुजम् पद्मासने सुखासीनम् ध्यायेत्तम् ध्यानमुद्रया ध्यायेत्तम् तापसम् मन्युम् मनोभीष्टकरम् परम् पृथिव्यापने महागन्धम् कल्पयामि आकाशापने महापुष्पम् कल्पयामि वायुवापने माधुवम् कल्पयामि रामज्ञापने नमः देवं कल्पयामि अमृतापने नमः अमृतोपहारं कल्पयामि परमापने नमः पञ्चोपचार पूजां समर्पयामि अस्मिन् अग्नौ तापस रुद्रमन्युम् आवाहयामि ॐ यस्ते मन्यो विधद्वद्रसाय कलहवोजः पश्यति विश्वमानुषक साख्यामना समाद्यन्त्वया युजा सहस्रतेन सहसा सहस्वता स्वाहा ॐ मन्युरिन्द्रो मन्युरेवासदेवो मन्युरो सावर्णो जातवेदाः मन्यम् विषयेण ते मानुजेर्याः पाहिनो मन्यो तपसा सजोषा स्वाहा ॐमपि मन्यो तव दस्तवे ध्यान्तपसा युजा विजहि शत्रोर अमित्रः वृत्रः दस्युः च विश्वावसोऽन्याफला त्वन्नः स्वाहा ॐ तम् हिमाञ्जाभिभोच्योजा स्वयम्भूर्भामो अभिमादिशाहः विश्वचर्चणिस्तहुरिस्तः प्रतनासुधेः स्वाहा ओमागस्तन्नपरे अस्मितमक्रत्वात् पितस्य प्रदेशः तन्त्वामन्यो अग्रचुर्जिहेणाहम् स्वातनोर्वरदेयायमे हि स्वाहा ॐ अयन्ते अस्त्युपमेक्षेण सहुरे विश्वधायः मन्या वज्रन्नभिमामावरस्वहना वदस्यो कृतवोऽध्यापे स्वाहा ॐ अभित्ते हि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरे जहोमि ते धरणम् मध्वाग्रमभा उपांश प्रथमापि भाव स्वाहा ॐ त्वया मन्या सरसमारुजन्तर्तमाणातो सृजदावृत्रः ऋग्मेश वायुधा संशिषाना अभिप्रयन्द्रनरो अग्निरोपा स्वाहा ॐ अग्निरिव मन्योच्यजतत्सहस्वसेनानेर्णसहरे भूतये हत्वा यजद्रोद्विभजस्वदेव जो विमानो विमृतो ॐ सहस्वमन्यो अभिवादिमत्मजम् ऋणम् प्रणम् रेहि चत्वर वग्रम् देवाजो नन्वारुरुद्रे देवसम् नयस एकजत्वम् स्वाहा ॐ एको बहो नामतिमञ्जलेषितो विषम् विषञ्युधये संशिषाधे अकृत्तरुत्वया युजा वयम् युवन्तम् घोषम् विजयाय कृण्महे स्वाहा ॐ विजय चक्रसेन्द्र इवानव प्रभो ओऽस्माकम् अन्यो अभिपापदेह प्रयम् देनाम सहरे गृणेव सिद्वादमुत्संयथ आबोध स्वाहा ॐ आभोच्च सहजा वज्रताय गतोऽभिवर्ष विभोधवत्तरम्
Kratvara no panjo sahamedje dimahadhanasya purota samdra bhesvaha Om samdra shandhanam abhayam samakrata masvabhyam dasam varunasya panjo Vayam dadha naradaya jatatra bhakparajita sopapanilayantam swaha Narada jaya jagat prabhu para jaya sa abhayam dam sa.